प्रधानमंत्री नरेंद्र मोदी कोविड प्रबंधने अदात् एकं नवं मन्त्रं यत्र रुग्णता तत्रैव उपचारः। वाराणस्यां लघूनि प्रभावितक्षेत्राणि विधाय येन प्रकारेण नगरेषु ग्रामेषु च प्रतिगृहम् औषधं वितरणस्य शंसा व्यधायितेन। देशे अधुना पर्यन्तं सूच्यौषधस्य 32,00,000,000 मात्रा प्रदत्ता। 18-चतुश्चत्वारिंशत् वर्षदेशीयम् आयुषो संयुज्य 3,70,000,092 प्राप्ता सूच्यौषधस्य मात्रा। बंगखात्यां चक्रवातागमनम्। भारतीय तटरक्षकबलेन दैशिकतटवर्ती राज्यानि अतिरिक्त सावधानतायै प्रोक्तानि। ओडिशायाः तटवर्ती जनपदेषु अपि एतस्य संसूचना। केन्द्र प्रशासनं तिरस्करणाय साधितोक्त कांग्रेस टूलकिट संबद्धं ट्वीट संदेशं ट्विटर द्वारा मैन्युपुलेटेड मीडिया उक्ते सति एतस्मै पत्रमेकं लिखितम्। ट्विटर इत्यस्य कार्यतां पूर्वाग्रह पूर्वानुमान पूर्वागत रणनीतित्वेनाह। इस्राएल फिलिस्तीन देशयोः अमेरिकनीतौ बृहत् परिवर्तनम्। संघर्षविरामस्य विहितं स्वागतम्। अनयोः भद्रतर भविष्यस्य उपायेषु चर्चा विधानम् अभवत्। अमेरिकराष्ट्रपति इस्राएल समर्थनाय प्राह। अभिवादे अहमस्मि नीतीश भारद्वाजः। भवतीनां च स्वागतं टीडी न्यूज़ वार्ता प्रसारणेऽस्मिन्। अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणा नरेंद्र मोदिना वाराणस्याः चिकित्सकैः, चिकित्सककर्मचारिभिः, अन्यैः आद्यपङ्क्तिस्थ स्वास्थ्यकर्मिभिः सह दृश्यश्रव्यतन्त्रमाध्यमेन संवादः विहितः। अस्मिन् अवसरे प्रधानमन्त्री कोरोना संक्रमण विरुद्धं संघर्षं सामूहिकदायित्वरूपेण प्रतिपादितवान्। हमारे कई अपनों को हमसे छीना है। मैं सभी लोगों को अपनी विनम्र श्रद्धांजलि देता हूं। के परिजनों के प्रति सांत्वना व्यक्त करता हूं। प्रधानमंत्री स्वकीय संवादे उक्तवान् यत् कोरोना रोगस्य द्वितीय चरणे भवद्भिः चिकित्सकैः, स्वास्थ्यकर्मिभिः च प्रत्येकं रोगिणः जीवनस्य रक्षायै अहर्निशं कार्यं क्रियते। स्वस्य समस्याभ्यः विश्रामात् च एभ्यः उपरि भूत्वा कार्यं कुर्वन्तः स्थिताः। एतस्मात् कारणात् यथा बनारसेन स्वयं सम्भालितः स्यात् तस्य चर्चा देशे अस्ति। आप सभी ने एक एक मरीज की जीवन रक्षा के लिए दिन रात काम किया। खुद की तकलीफ, आराम, इन सब से ऊपर उठकर जी जान से जुटे रहे, काम करते रहे। आपकी इस तपस्या से बनारस ने जिस तरह इतने कम समय में खुद को संभाला है, आज देश में उसकी चर्चा हो रही है। सहैव प्रधानमन्त्रिणा उक्तं यत् अधुनैव अस्माभिः बनारसे पूर्वाञ्चलस्य च ग्रामीणक्षेत्रेषु अवधातव्यमिति। इदानीम् अस्माकं नवो मन्त्रः यत्र रुग्णता तत्रैव उपचारः।
अस्मिन् सिद्धान्ते लघूनि लघूनि प्रभावितक्षेत्राणि विधाय येन प्रकारेण नगरेषु ग्रामेषु च प्रतिगृहम् औषधं वितरन्ति कार्यमिदं बहु सम्यक् अस्ति। तेन इदमपि उक्तं यत् अस्माकं युद्धम् अदृश्येन बहुरूपधारिणा शत्रुणा सह अस्ति। अस्मात् अस्माभिः स्वकीयाः बालकाः रक्षितव्याः। एतदर्थं विशेषतः सज्जाः विधेयाः। हमें याद रखना है कि हम भारते महामारीं निराकर्तुं सूच्यौषधाभियानं द्रुतगत्या प्रचलति। अस्मिन् क्रमे साम्प्रतं यावत् देशे 9.32 कोटितोप्यधिकानि। मन्त्रालयेन प्रतिपादितं यत् षष्ट्यायुवर्गस्य प्रायः 63 लक्षोत्तर 5 कोटिमिताः जनाः सूच्यौषधस्य प्रथमां मात्राम् अथ 81 लक्षोत्तरैक कोटि जनाः सूच्यौषधस्य मात्राद्वयमपि प्राप्तवन्तः। केन्द्रीय स्वास्थ्य मंत्रालयानुसारं गतदिने भूयोपि 63,000,13 लक्षमितेभ्यः लाभार्थिभ्यः सूच्यौषधं प्रदत्तम्। तेषु 18 वर्षतः 44 वयोवर्गीयाः 63,000,000 लक्षमिताः जनाः आसन्। ध्येयं यत् समस्तेऽपि देशे अधुनावधि उक्तायुवर्गस्य 73,000,092 लक्षमिताः जनाः सूच्यौषधं प्राप्तवन्तः। स्वास्थ्य परिवार कल्याण मंत्रालयस्य अनुसारं देशे कोरोना रोगेण नवाः संक्रान्ताः 69,000,2 लक्षाधिकाः सम्मुखीभूताः। तत्रैव 95,257,000,3 लक्षाः संक्रान्ताः संक्रमणात् विमुक्ताः स्वस्थीभूताः च। अस्मिन् समये संक्रान्तानां सक्रिया संख्या 25,927,030 लक्षा अभवत्। केन्द्रीय स्वास्थ्य मंत्रिणा डॉक्टर हर्षवर्धनेन दृश्यश्रव्य तंत्र माध्यमेन कोरोना संक्रमणस्य वर्तमानस्थितौ सूच्यौषधाभियाने च नवराज्यानां केन्द्रशासितप्रदेशानां च स्वास्थ्यमन्त्रिभिः सह उपवेशनं। केन्द्रीय स्वास्थ्य मंत्रालयेन अखिल भारतीयायुर्विज्ञान संस्थानस्य प्रमुखः डॉक्टर रणदीप गुलेरियाः दृश्यश्रव्यतन्त्र माध्यमेन कोरोना संक्रमण कृष्णकवक रोग विषये अपि जनान् सावधानान् कृतवान्। तेन अस्य लक्षणानाम् उपचारस्य च विषयं स्पष्टीकुर्वता उक्तं यत् अस्माभिः अस्य प्रकोपस्य रोधाय ध्यानं देयम्। एतदर्थं च मधुमेहस्य स्तरं सम्यक्तया नियन्त्रयितव्यम्। स्टेरॉयड इत्यस्य अल्पप्रयोगः विधातव्यः इत्यादि वार्ताः ध्यातव्याः। If you have crusting in your nose, headache, you have pain or swelling of one part of your face, or there is decreased sensation or discoloration of the face, then you may have what we call rhinocerebral orbital mucormycosis, which is the fungus. It infects the nose, sinuses, and can then go on into the orbit and also into this brain. केन्द्रीय श्रम मंत्री संतोष गंगवारः ह्यः केन्द्रीय क्षेत्रे विभिन्न कार्येषु अनुसूचित श्रमिकेभ्यः प्राह यत् सर्वकारेण श्रमिकाणां वेतने महाहारार्थे चापि वृद्धिः विहिता। तेनोक्तं यत् अनेन देशे केन्द्रीय क्षेत्रे कार्यरतेभ्यः प्रायः 1.5 कोटि श्रमिकेभ्यः लाभो लब्धः। विदेशमन्त्री एस जयशंकरः मे मासस्य 24तः 28 दिनाङ्कं यावत् संयुक्तराज्यामेरिकीय यात्रायै यास्यति। असौ तत्र स्वीय समकक्षीयेण विदेशमन्त्रिणा एंटनी ब्लिंकन इत्यनेन सह चर्चां करिष्यति। तत्र विदेशमन्त्री संयुक्तराष्ट्रस्य महासचिवेन सह मेलनमपि विधास्यति। भारत संयुक्तराज्यामेरिका देशयोः मध्ये सम्बद्ध सहयोगे आर्थिक सहयोगे च वाणिज्य मंचे सह वार्ता अपि भविष्यति।
केन्द्र सर्वकारं तिरस्करणाय साधितोक्त कांग्रेस टूल किट संबद्धं ट्वीट सन्देशं ट्विटर द्वारा मैन्युपुलेटेड मीडिया उक्ते सति एतस्मै पत्रमेकं लिखितम्। ट्विटर इत्यस्य कार्यतां पूर्वाग्रह पूर्वानुमान पूर्वागत रणनीतित्वेन उक्तम्। महाराष्ट्र राज्ययोः तटीय क्षेत्रेषु ताउते नाम्नः चक्रवातकारणात् महती क्षतिः जाता। तत्र साहाय्योद्धारकार्याणि प्रचलन्ति। एतस्मात् कारणात् एव मुम्बईं निकषा समुद्रे P305 जलपोतः निमग्नः। अत्रत्याः परं प्रायः 88,100 जनाः स्थिताः, प्रायः 51 जनानां शवाः प्राप्ताः। तत्रैव रक्षामन्त्रिणा राजनाथसिंहेन ताउते चक्रवात प्रभावित क्षेत्रेषु साहाय्योद्धार अभियानम् इत्यस्मै सशस्त्र बलानां भारतीय तटरक्षकाणां च प्रयासाः श्लाघिताः। इस्राएल हमास द्वारा गाजा क्षेत्रे 11 दिवसेभ्यः प्रवृत्तं युद्धम् अभिलक्ष्य घोषणा विहिता। इस्राएल देशस्य सुरक्षा मन्त्रिमण्डलेन गाजापट्ट्यां युद्धविरामाय स्वीकृतिः प्रदत्ता। सममेव तत्र दशकेषु साम्प्रतं यावत् सर्वाधिक भीषण संघर्षं समाप्तिमेति। विगतैक 11 दिवसतः प्रवृत्ते अस्मिन् संघर्षे गाजा क्षेत्रे 32,200 जनाः हताः। संयुक्त राज्य अमेरिकीय राष्ट्रपतिना तावत् संघर्ष विरामः श्लाघितः। प्रिय वीक्षकाः, वार्तावली इति संस्कृत साप्ताहिक पत्रिकायाः अभिनवाङ्क प्रसारणमद्य सायं 6 वादने भविष्यति। तत्रैव पुनः प्रसारणं यथाशक्यं रविवासरे प्रातः 9:30 वादने भविष्यति। वार्ता संस्करणमेतत् सम्पद्यते अधुना। अभिनववार्ताभिः सह पुनरुपस्थास्यामः। भूयात् तावत् मङ्गलम्।